ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयातिरतरश्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुघाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्कयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोऽपि न यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम। भूतेर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अद एकत्रिंशत्तमोऽध्यायः। श्रीभगवानुवाच कर्मणा दैवनेन्द्रेण जन्तुर्देहोपपत्तये स्त्रिया प्रविष्ट उदरं पुंसोरेदगणाश्रयः कललं त्वेकरात्रेण पञ्चरात्रेण बुद्बुदं दशाखेन तु कत्कण्डु पश्येदं वा ततत्परं मासेन तु शिरोद्वाभ्यां बाह्वक्रान्त्यङ्गविग्रहः न कलोमास्ति चर्माणि लिङ्गच्छिद्दोद्भवस्त्रिभिः चतुर्भिर्दातवः सप्त पञ्चभिक्षुत्रिडुद्भवः षड्भिर्जया जरायुणावीदः कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्दानपानाद्यै आरे दद्दातुरसम्मदे छेदे बिन्मूत्रयोर्गर्ते स जन्तुर्जन्तु सम्भवे कृमिभीक्षतः सर्वाङ्ग सौकुमार्यात् पृथक् प्रतीक्षणं मूर्छामाप्नोत्यरुक्लेश तत्र त्रैशुद्धितैर्मुहुः कटुतीक्ष्णोष्णलवण रूक्षाम्लादिभिरुर्बणैः मातृभुक्तैरुपस्पृश्य सर्वाङ्गोतितवेदनः उल्बेन संवृतस्तस्मिन् मिन्नत्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोदरः अकल्पस्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्मजन्मशदोद्भवं स्मरन् दीर्घमनुच्छ्वासं शर्म किं नाम विन्ददे आरभ्ये सप्तमन्मासात् लब्धबोधो विवेपितः नैकत्रास्ते सूदिवादैर्विष्टा भूरिव सोदरः नादमान ऋषिर्भीद सप्तभद्रिकृताञ्जलिः सुविदतं विक्लवया वाजायेनोदरेऽर्पितः जन्तुरुवाच तस्योपसन्नमविदुं जगदिच्छयात् नानातन्नोर्भुवि चलचरणारविन्दं सोऽहं व्रजामि शरणं ह्यकुतो भयं मे येनेदृशी गतिरद्दर्श्यत सतोऽनुरूपा
यस्त्वत्र बद्ध इव कर्म विरावृतात्मा भूतेन्द्रियाशयमयीव मलम्ब्यमायाम् आस्ते विशुद्धमविकारखण्डबोधम् आदप्यमान हृदये वसिदं नमामि यः पञ्चभूतरजिते रहितः शरीरे चन्नो यदेन्द्रियगुणोऽर्थचिदात्मकोऽहम् तेन विकुण्ठमहिमानमृशं तमेन वन्दे परं प्रकृतिपूरुषयो पुमांसम् यन्माययोरुगुणकर्म निबन्धनेऽस्मिन् सांसारिके पदिचरं स्तदिभिर्श्रमेण नष्टस्मृति पुनरयं प्रवृणेद लोकं युक्त्या कयामहदनुग्रहमन्दकिरेण ज्ञानं यदेतदददात् कदमः सदेव त्रैकालिकं स्थिरचरेष्वनुवर्तितांशः तं जीवकर्म पदवीमनुवर्तमान तावत्त्रयोपशमनाय वयं भजेम देहेऽन्यदेकविवरे जठराग्निनास्विर्विन्मूत्रकूपपतितो वृषतत्तप्तदेहः इच्छन्निदो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् कदानु येनेदृशीं गतिमसौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यते कृतेन सदीनदादक को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं दिशणया ननु सप्तभर्द्रिः शारीरिके दशमशरीरप्यः स्वदेहे यत्सृष्टया तमकं पुरुषं पुराणं पश्ये बहिर्हृदि चैत्यमिव प्रतीतं शोकं वसन्नपि विभो बहुदुःखवासं गर्भान् निर्जिगमिषे बहिरन्धकूपे यत्रोपयातमुपसर्पदि देवमाया मिथ्यामधिर्यद्धनसंसृतिचक्रमेतत् तस्मादकं विगतविक्लव उद्धरिष्य आत्मानमाशु तमसः सुहृदात्मनैव भूयो यदा व्यसनमेतदनेकरन्ध्रं मामे भविष्यदुपसादित विष्णुपादकं कपिल उवाच एवं कृतमधिर्गर्भे दशमास्यस्तु वन् ऋषिः सद्यक्षिपत्यवाचीनं प्रसूतैसूतिमारुतकां तेनावसृष्टसखसां कृत्वा वाक्षिर आतुरकां विनिष्क्रामधिकृच्छ्रेण निरुच्छ्वासोऽखदस्मृतिः पतितो भुव्यसङ्मूत्रे विष्टा भूरिव चेष्टते रोरुयदि गदे ज्ञाने विपरीतां गतिं गदक परच्छन्दं न विदुषा पुष्यमाणो जनेन सखा अनभिप्रेतमापन्नग प्रत्याकादुमणिमुनीश्वरः शायिदो शुचिपर्यङ्गे जन्दुस्वेदजदूषिते नेशकण्डूयनेनाग्नाम् आसन्नोत्थानचेष्टने तुद्यन्त्यात्मत्वदं तंशां मशगामत्कुणादयः रुदन्तं विगतज्ञानं कृमयकृमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौरगन्धमेव च अलब्धापि स्तदिज्ञाना अदिद्धं मन्युषु चार्पितः सखदेहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामीष्वन्दाय चात्मनः भूतै पञ्चभिरारब्धे देहे देह्य बुधो सकृत् अहं मम्येत सद्ग्राहकः करोति कुमतिर्मतिं तदर्थं कुरुते कर्म यद्बन्धो यादि संसृतिं योनुयादि तदत्क्लेशम् अविद्या कर्म बन्धनः यद्यस्सब्दिपदि पुनः शिष्णोदरकृतोद्यमैः आस्तितो रमते जन्तु तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिशीर्ष्रीर्यशक्षमा शमोदमो भगवश्चेदि यत्सगाद्यादि संक्षयं तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्यो चोच्येषु योषित् क्रीडा मृगेषु च न तदास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित् सङ्गात् यदा पुंसो यदा तत्सिंगदः प्रजापति स्वां दुहितरं दृष्ट्वा तद्रूपदर्शितः रोहिद्भूतां सोऽन्वदावदृक्षरूपो हदत्रभः तत्सृष्टसृष्टेषु को न खण्डितदीपुमान् ऋषि नारायण मृदे योषिन्मेघमाययां बलं मे पश्य मायायाः स्त्रीमय्या जयिनो दिशां या करोति पदाक्रान्तन् भ्रूविजृम्भेण केवलम् संगं न कुर्यात् प्रमदासु जादु योगस्य पारं परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निरयद्वारमस्य योपयादि शनैर्माया योषिदेव विनिर्मिता तामीक्षेतात्मनो मृत्युं तृणैकूमपि वावृतं या मन्यते पदिं मोहान् मन्माया मृषभायदीं
स्त्रीत्वां स्त्रीसङ्गदः प्राप्तो वित्तापत्यगृहप्रदं तामात्मनो विजानीयात् पत्यपत्यगृहात्मकं दैवोपसादिदं मृत्युं मृगयोर्गायनं यदा देहेन जीवभूतेन लोगालोगामनुव्रजन् भुञ्जान एव कर्माणि करोत्यव्विरतं पुमान् जीवो ह्यस्यानुगो देहो भूतेन्द्रियमनोमयः तन्निरोध्यस्य मरणमाम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिसानस्य द्रव्येच्छा योग्यदा यदा तत्पञ्चत्वमहं मानात् उल्पत्तिर्द्रवसदर्शनं यदा क्षोणद्रवावय दर्शनो योग्यदा यदा तदैव चक्षुषो द्रष्टुर्द्रष्टृत्वा योग्यदानयोः तस्मान् कार्यसन्द्रांसो न कार्पण्य न सम्भ्रमः बुद्ध्वा जीवगतिं धीर्यो मुक्तसङ्गश्चरेदिहा सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया माया विरचिते लोके चरेण्यस्य कळेबरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने जीवगतिर्नामैकत्रिंशतितमोऽध्यायः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरु भगवन् नमस्ते। थैंक यू।